श्रीगणेशाय नमः। अथ श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। गृहराज सुधापायी राकातिथ्यभिलासुकः। कालदृष्टे कालरूपः श्रीकण्ठहृदयाश्रयः। विधुं तु दासैङ्गिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। य पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा। ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम्। सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। गृहराज सुधापायी राकातिथ्यभिलासुकः। कालदृष्टे कालरूपः श्रीकण्ठहृदयाश्रयः। विधुं तु दासैङ्गिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। य पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा। ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम्। सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। गृहराज सुधापायी राकातिथ्यभिलासुकः। कालदृष्टे कालरूपः श्रीकण्ठहृदयाश्रयः। विधुं तु दासैङ्गिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। य पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा। ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम्। सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकाय सदा क्रोधी
चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुं तु दासैङ्गिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः या पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुं तु दासैङ्गिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः या पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुं तु दासैङ्गिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः या पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलासुकः
कालदृष्टे कालरूपः श्रीकण्ठहृदयाश्रयः विधुं तु दासैङ्गिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंश्रो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः य पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नरः।